ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथष्टमोऽध्याय श्रीशुकवाच गर्गः पुरहतो राजन् यदूनां सुमहात्वा व्रजं जगामनन्दस्य वसुदेव प्रचोदितः तं दृष्ट्वा परमप्रीतः स प्रत्युत्थाय कृताञ्जलि आनर्चाधोक्षजधिया प्रणिपातपुरःसरं सुपविष्टं कृतातिथ्यं गिरासुनृतया मुनिं नन्दयित्वा ब्रवीत् ब्रह्मन् पूर्णस्य करवामकिं महद्वचलं नृणां गृहीणां दीनचेतसां निःश्रेयसाय भगवान् कल्पते नान्यथा क्वचित् ज्योतिषामयनं साक्षात् यत्यज्ञानवतीन्द्रियं प्रणीतं भवता येन पमान् वेदपरावरं त्वं हि ब्रह्मविदां श्रेष्ठ संस्कारान् कर्तुमर्हसि बालयोर्नयोर्नृणां जन्मना ब्राह्मणो गुरुः। गर्गोवाच यदूनामहमाचार्यः ख्यातश्च भुवि सर्वतः स्वतं मया संस्कृतं ते मन्यते देवकी सुतं कंसः पापमधिसख्यं तव चानकतन्दुभे देवक्या अष्टमो गर्भो न स्त्री भवितुमर्हति यदि सञ्चन्ते यत्श्रुत्वा देवक्या दारिकावचः अपि हन्ता कथाशङ्कस्तर्हि तन्नो नयो भवेत्। नन्दोवाच अलक्षतोऽस्मिन् रहसि मामकैरपि गोब्रजे कुरुद्विजाति संस्कारं स्वस्ति वाचनपूर्वकं। श्रीशुकवाच एवं सम्प्रार्थितो विप्र स्वचिकीर्षतमेव तच्चकारनामकरणं गूढो रहसि बालयो। गर्ग उवाच अयं हि रोहिणीपुत्रो रमयन् सुरदो गुणैः आख्यास्यते राम इति बलाधिक्यात् बलं विदुः। यदूनां पृथग्भावात् सङ्कर्षणवसन्त्यत आसन् वर्णास्त्रयो यश्व गृह्णतो न युगं तनुः शुक्लो रक्तस्तथापीत इदानीं कृष्णतां गतः प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजः वासुदेव इति श्रीमान् अभिज्ञासम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सदस्यते गुणकर्माणुरूपाणि तान्यहं वेदनो जनाः एष भस्रिय आधास्यत् गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यथ पुराणेन ब्रजपथे साधवोदस्य पीडिताः अयाजके रक्ष्यमाणा जग्युर्दस्युं समेधिताः य एतस्मिन् महाभागा प्रीतिं कुर्वन्ति मानवा नारयोऽपि भवन्त्येतान् विष्णुपक्षानिवासुराः तस्मान्नन्दात्मजोऽयं ते नारायणसमो गुणैः श्रिया कीर्त्यानुभावेन गोपा यश्वसमाहितः इत्यात्मानं समादिश्य गर्गे च स्वगृहं गते। नन्दः प्रमथितो मेने आत्मानं पूर्णमाशुषं कालेन व्रजताल्पेन गोकुले रामकेशवौ जानभ्यां सह बाणभ्यां रङ्गमाणो विजयवतुः तावङ्ग्रे युग्ममनुकृष्य सरीसृपन्तो घोषप्रघोषरुचिरं व्रजकर्दमेषु तन्यादहष्टमनसा वनुसृत्य लोकं मुग्धप्रभीतवदुते वदुपेयतुरन्तिमात्रो तन्वातरो निजसुतो घृणया स्रवन्तो पङ्काङ्गरागरुचिराबुपगुह्यदोर्भ्यां दत्त्वास्तनं प्रपिबतो स्म मुखं निरीक्ष्य मुग्धस्मिताल्पदशनं ये तु प्रमोदं यरिभङ्गनादर्शनीय कुमारलीलावन्तव्रजे तद्बला प्रगृहीतवच्छै वत्सैरितस्ततो भावनुकृष्यमाणो प्रेक्ष्यन्त्योज्जतगृहा जहसन्त्यः शृङ्ग्यग्निदृष्टसजलद्विजकण्टकेभ्यः क्रीडापरावतिचलो स्वसुतो निषेद्धं गृहाणि कर्तुमपि यत्र न तज्जनन्यशेकात् आपतुरलं मनसो नवस्थाम् कालेनाल्पेन राजर्षे रामः कृष्णश्च गोकुले अकृष्टजानुभीपद्भिर्वचक्रमतरुञ्जसा ततस्तु भगवान् कृष्णो वयस्यैर्व्रजबालके सह रामो व्रजस्त्रीणां चक्रीडे जनयन्मुदं कृष्णस्य गोप्योरुचिरं वीक्ष्य कौमारचापलं शृण्वत्यः किल तन्मातुरिति होचु समागताः वत्सानुमञ्चन् क्वचित् समये क्रोशसञ्जातः सस्तेयं स्यादवत्यतदधिपय कल्पितैस्तेययोगै मर्कान् भोक्ष्यन् विभजति स चेन्नातिभाण्डं भिनत्ति द्रव्यालाभे सगृहे कुपितो यात्युपक्रोश्यतोकान् हस्ताग्राह्ये रचयति पीठकोलूखलाद्यै छद्रं यन्तर्निहितवयुनः शक्यभाण्डेषु तद्वेत् ध्वान्तागारे धृतमणिगणं स्वाङ्गमरथप्रदीपं काले गोप्यो यर्हि गृहकृत्येषु सभ्यग्रचत्ता एवं धाष्ट्यानुसति कुरुते मेहनादीनिवास्तोस्तेयोपायैर्व्रचतकृति सुप्रतीको यथास्ते इत्थं स्त्रीभिः सभयनयन श्रीमुखालोकिनीभिः व्याख्यातार्थः प्रयसतमुखी नैयुपालब्धुमेत्थत् एकदा क्रीडमानास्ते रामाद्या गोपदारका कृष्णो व्रतं भक्षतवानिति मात्रे न्यवेदयन् सा गृहीत्वा करे कृष्णम् उपालभ्यते श्रीनिगृशोदाभय सम्भ्रान्तप्रेक्षणाक्षमभासत कस्मान्मृतमतान्तात्मन् भवान् भक्षतवान् रः वदन्ति तावकायुवेते कुमारास्ते कृजोप्यं श्रीकृष्णवाच नाहं भक्षतवानं व सर्वे मिथ्याभिशंसनः यदि सत्यग्रस्तर्हि समक्षं पश्य मे मुखं यद्येवं तर्हि व्यादेहित्यक्तः स भगवान् हरे व्यादत्याव्याहतेश्वर्यः क्रीडामनुजबालकः सा तत्र तदृशे विश्वं जगत्साष्णोजकं दिशः सादृद्वीपाब्धिभूगोलं स्वया सवा यज्ञन्दतारकं ज्योतिश्चक्रं जलं तेजो नभस्वान् वेदेव च वैकारकाणीन्द्रियाणि मनोमात्रागुणस्तुतः एतद्विचित्रं सहजीवकाल स्वभावकर्मा शैलिङ्गभेदं सूनस्तनोभिक्षपदार्थाश्चै व्रजं सहात्मानमवापशङ्कां किं स्वप्न एतदुदेव माया किं वा मदीयो बतबुद्धिमोह अतोऽयमस्यैव ममार्भकस्य यः कश्चनोत्पत्तिकात्मयोगः अथो यथा वन्नवितर्कगोचरं चेतो मनः कर्मवचो विरञ्जसा
यदाश्रयं येन यतः प्रतीयते सुदुर्विभाभ्यं प्रणतास्मि तत्पदम् अहं ममासु पत्रेश मे सुतो ब्रजेश्वरस्य किलपित्तवा सदे गोप्यश्च गोपास गोदनाश्च मे यन्माय यत्थं कुमति समे मतिः यत्थं विदित तत्त्वायां गोपिकायां स ईश्वर वैष्णवीं यतनोन्मायां पुत्रस्नेहमयीं विभो सद्यो नश्च स्मृतिर्गोपी सारोऽप्यारोहमात्मजं प्रवृद्धस्नेहकलिलहृदयासीद् यथा पुरा त्रय्या चोपनिषद्भिश्च साङ्ख्ययोगेश्व सात्वते उपगीयमानमाहात्म्यं हरिं सामन्यतात्मजं राजोवाच नन्दः किमकरोत् ब्रह्मन् श्रिय एवं महोदयं यशोदा च महाभागा पवो यस्यासनं हरिपितॄणान्न विन्देतां कृष्णो दारार्भकयेतं गायन्त्यद्यापि कवयो यल्लोकशमलापहं श्रीशुकवाच द्रोणो वसूनां प्रभो धरया सहवारया करिष्यमाण आदेशात् ब्रह्मणस्तमवाचः जातयोर्नो महादेवे भुवि विश्वेश्वरे हरे भक्तिश्चात् परमालोको येयाञ्जो दुर्गतिं हत्तरेत् आश्रित्यक्तः स भगवान् ब्रजे द्रोणो महायशा यज्ञेनन्दधिख्यातो यशोदासाधराभवत् ततो भक्तिर्भगवती पुत्रीभूते जनार्दने दम्पत्यो नितरामासीत् गोपगोपीषु भारत कृष्णो ब्रह्मण आदेशं सत्यं कर्तुं व्रजे विभुः सह रामो प्रशंसचक्रे तेषां प्रीतिः स्वलीलया यज श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे विश्वरूपदर्शनेष्टमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय नवमोऽध्याय श्रीशुकवाच एकताग्र्यदाशीषु यशोदानन्दगेहिनी कर्मान्तरनियुक्तासु निर्ममन्थ स्वयं दधीयानि यानि ह गीतानि तद्वालचरितानि च दधि निर्बन्धने काले स्मरन्ति तान्यगायत क्षौमम्बास पृथुकटितटे बिभ्रतिसूत्रनद्धं पत्रस्नेहस्मृतकुचयकं जातकम्पं च शुभ्रो रज्ज्वाकर्षश्रमभुजचलत्कङ्कणो कुण्डले च शून्यं वक्त्रं कवरवसनन्मालती निर्ममन्थ त्वं स्तन्यकामासाद्यमथनन्तीं जननीं हरि गृहीत्वा दधिमन्थानं निषेधत्प्रीतिमावहन् तमङ्कमारूढमपायत्स्तनं स्नेहस्वतं सस्मितमीक्षति मुखम् अतृप्तमत्सृज्य जवेन सा यावत्सज्जमाने पयसि त्वधिश्रुते सञ्जातकोपस्फुरितारुणाधरं सन्दश्य दद्भिर्दधिपन्तवाजनं भित्त्वा मृषाश्रुदृशदश्मनारहो जघास हेयङ्गपमन्तरं गता उत्तार्य गोपी सुश्रुतं पया पुनः प्रविश्य सदृश्य च दध्यपत्रकं भग्रं विलोक्य स्वसुदस्य कर्म तज्जहासतं चापि न तत्र पश्यति ऊलूखलाङ्ग्रेरुपरि व्यवस्थितं मर्काय कामं ददतं सचिस्मृतं हेयङ्गपं चौर्यवशङ्क्यदक्षिणं निरीक्ष्य पश्चात् सुतमागमच्छने तामात्य अष्टिं प्रसमीक्ष्य सत्वरस्ततो वदवरुह्य पससारभीतपद्गोप्यान्वधावन्न यमापयोगिनां क्षमं प्रविष्टं तपसैरितं मनः अन्वञ्जमाना जननी बृहच्चल श्रोणिभराक्रान्तगति सुमध्यमा जवेन विश्वं सुतकेशबन्धनच्युतप्रसूनानुगतिप्रामृशात् कृताकसं तं प्रवृदन्तमक्षणे कर्षन्तमञ्जन्मशिणे स्वपाणिना उद्वीक्षमाणं भयभीवलेक्षणं हस्ते गृहीत्वा विषयन्तवागुरत् त्यक्ता यष्टिं सतम्भीतं विज्ञायार्भगवत्सला एष किलतं बद्धुं दाम्ना तद्वीर्यकोविदा न चान्तर्न बहिर्यश्च न पूर्वं नापचा परं पूर्वापरं बहिश्चान्तर्जगतो यो जगच्चयः तं मत्वात्मजमव्यक्तं मर्त्यलिङ्गमदोक्षजं गोपिकोलुखले दाम्ना बबन्धप्राकृतं यथा तद्दामवद्यमानस्य स्वार्वकस्य कृताकसाद्व्यङ्गुलोनमभुत्तेन सन्दधेन्यच्च गोपिका यदासीत् तदपि न्यूनं तेनान्यदपि सन्दधे तदपि द्व्यङ्गुलं नूनं यदि यदा दत्तबन्धनम् एवं स्वगेहदामानि यशोदा सन्द्यदत्तपि गोपीनां सुस्मयन्तीनां स्मयन्ती विस्मृता भवम् स्वमातु शून्यगात्राय व्यस्त्रस्तक्कवरस्त्रजः दृष्ट्वा परिश्रमं कृष्णः कृपयासीत् स्वबन्धने एवं सन्दर्शदायुङ्ग हरणावृत्त्यवश्यता स्ववशेनापि कृष्णेन यस्येदंशेश्वरं वशे नेमं विरिञ्चो न भवो न श्रीरप्यङ्ग्यसंश्रया प्रसादं लेभिरे गोपी यत्यत्प्रापविमुक्तिदात् नायं सुखाप भगवान् देहिनां गोपिका सुधा ज्ञानिनां चात्मभूतानां यथा भक्तिमतामिह कृष्णस्तु गृहे कृत्येषु व्यग्रायां मातरि प्रभु अद्राक्षीदर्जुनो पूर्व्यं गुह्यको धनदात्मजो पुरा नारदशापेन वृक्षतां प्रापितो मदात् नलकूवरमणिग्रीवा व्यतिख्यातो श्रियान्वितो जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीप्रसादो नाम नवमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओं नमो भगवते वासुदेवाय अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम् अथ दशमोऽध्याय राजोवाच कथितां भगवान्नेतत्त्वयो शापस्य कारणं यत्यद्विगर्हितं कर्म येन वा देवर्षिस्तमः श्रीशुकवाच रुद्रश्चानुचरो भूत्वा सद्रप्तो धनदात्मजो कैलासोपवनेरम्य मन्दाकन्या मदोत्कटो वारुणीं मदरां पीत्वा मदा गुरुनितलोचनो श्रीजनैरनुगायद्भिश्चिरदूपस्फुदैवने अन्तः प्रविश्य गङ्गायां भोजवनराजिनी
चक्रीडतुर्युवतिभिर्गजा व्यवकरेणभिः यदृच्छया च देवर्षि भगवांस्तत्र कौरव अपश्यन्नारदो देवो क्षीवाणो समबध्यत तं दृष्ट्वा पीडिता देव्यो व्यवस्त्रास्पापशापशङ्किताः वासांसि पर्यदो शीघ्रं व्यवस्त्रो नैव गुह्यको तौ दृष्ट्वा मदरामत्तो श्रीमदान्धोऽसुरात्मजो तयोरनुग्रहार्थाय शापं दास्यन्नतं जगो श्रीनारदवाच नयन्योज्यसदोज्योषान् भद्रभृंशोर्जो गुणः श्रीमदादाभिजात्यादिर्यत्र स्त्रीद्यूतमासव हन्यन्ते पशुभो यत्र निर्दयरजतात्मभिः हन्यमानैरमं देहमजरामृत्युनश्वरं दैवसंगतमप्यन्त कृमिवड्भस्मसंगतं भ्रौतदृक्तत्कृते स्वार्थं किं वेदनिरयो यतः देह किमन्नदातस्वं निषेक्तुर्मातुरेव च मातुः पितृबाबलिन केतुरग्नेशनोऽपि वा एवं साधारणं देहम् अव्यक्तप्रभाप्यं को विद्वानात्मसात् कृत्वा हन्ति जन्तुर्निदेशतः असदः श्रीमदान्धस्य दारिद्र्यं परमञ्जनम् आत्मोपम्येन भूतानि दरिद्रः परमीक्षते यथा कण्टकविद्वाङ्गो जन्तुर्नेच्छति तां यथां जीवसाम्यं गतो लिङ्गेर्न तथा बद्धकण्टकः दरिद्रो निरहस्तम्भो मुक्तः सर्वमदैर्यः कृच्छं यदृच्छ्याप्नोति तद्धि तस्य परं तप नित्यं चक्षाम देहस्य दरिद्रस्यानकाङ्क्षिणः इन्द्रियाण्यनि शस्यन्ति हिंसापि विनिवर्तते दरिद्रस्यैव युज्यन्ते साधवः समदर्शनः सद्वीक्षणोति तं वर्षं तत् आराद्विशुध्यति साधूनां समचित्तानां मुकुन्दचरणैषणाम् उपेक्षैक्यं धनस्तम्भैरसद्भैरसदाश्रयै मदहं मत्तयोर्माभ्या वारुण्या श्रीमदान्धयोः तमोमदं हरिष्यामि स्त्रैणयोरजतात्मनः यदि मौलोकपालस्य पुत्रो तमप्लुतोन्न विवासतमत्मानं विजानीत सुधर्मदो अथो रतस्थावरतां स्यातां नैवं यथा पुनः स्मृतिस्यान्मत्प्रसादेन तत्रापि मदनुग्रहात् वासुदेवस्य सान्निध्यं लब्ध्वा दिव्यसरच्छते प्रत्यस्वर्लोकतां भूयो लब्धभक्तिर्भविष्यतः श्रीशुकवाच एवमुक्त्वा स देवर्षिर्गतो नारायणः सर्वं नलकूपरमणिग्रीवा वासतुर्यमलार्जुनो ऋषिर्भागवतमख्यस्य सत्यं कर्तुं वचोहरिः जगामशनकैः सत्र यत्रास्तां यमलार्जुनो देवर्षिर्मे प्रियतमो यदिमो धनदात्मजो तत्तथा साधयिष्यामि यद्गीतं तन्महात्मना इत्यन्तरेणार्जुनयो कृष्णस्तु यमयोर्ययो आत्मनिर्वेशमात्रेण तिर्यग्गतमलूखलं बालेन निष्कर्षयतान्यगुलूखलं तद् दामोदरेण तरसोत्कलताङ्घ्रिबन्धौ निष्पेततु परमविक्रमतातिदेव स्कन्दप्रवालपिटवो कृतचण्डशब्दो तत्र श्रिया परमया ककुभस्फुरन्तौ श्रद्धावपेत्य कुजयोरिवजातवेदा कृष्णं प्रणम्य शिरसा खिललोकनाथं बद्ध्वाञ्जलिविरजसा विदमोचतु स्म कृष्ण कृष्णमहायोगिन्स्त्वमाद्यपुरुषपरव्यक्ताव्यक्तमिदं विश्वं रूपं ते ब्राह्मणा विदुः त्वमेकः सर्वभूतानां देहास्वात्मेन्द्रियस्वरः त्वमेव कालो भगवान् विष्णुरव्य ईश्वरः त्वं महान् प्रकृते सूक्ष्म रजः सत्त्वतमो मयि त्वमेव पुरुषोऽध्यक्षः सर्वक्षेत्रविकारवेत् गृह्यमाणेस्त्वमग्राह्यो विकारैः प्राकृतिर्गुणैः कोऽन्विहारते जज्ञातं प्राक्सिद्धं गुणसंवृतः तस्मै तुभ्यं भगवते वासुदेवाय वेदसे आत्मद्योतगुणैश्चन्यमहिम्ने ब्रह्मणे नमः यस्यावतार ज्ञायन्ते शरीरेष्वशरीरिणः तैस्तैरतुल्यातिशैर्वीर्ये देहेष्वसंज्ञतैः स भवान् सर्वलोकस्य भवाय विभवाय च अवतीर्णोऽंशभागेन साम्प्रतं परिताशतं नमः परमकल्याण नमः परममङ्गल वासुदेवाय शान्ताय यदूनां पतये नमः अनुजानिहि नो भूमस्तवानुचरकिङ्करौ दर्शनं नो भगवत ऋषिरासीदनुग्रहात् वाणीगुणानुकथने श्रवणं कथायां हस्तौ च कर्मसु मनस्तवपादयोर्न स्मृत्यां शिरस्तवनिवास जगत्प्रणामे दृष्टि सतां दर्शनेस्तु भवत्तनूनां श्रीशुकवाच यत्थं संकीर्तदस्ताभ्यां भगवान् गोकुलेश्वरे दाम्ना चोलुखलेबद्ध प्रसन्नः गुह्यकौ श्रीभगवानुवाच ज्ञात मम परेवेते दृष्णाकरुणात्मना यत्श्रीमदान्धयोर्वाग्भिर्बिभ्रंशोऽनुग्रहकृतः साधूनां समचित्तानां सुतरां मत्कृतात्मनां दर्शनान्नो भवेद्बन्धः पंसोक्ष्णो सवितुर्यथा तद्गच्छतं मत्परमो नलकूपरसाधनं सञ्जातो मयि भावो वाम् ईप्सितः परमो भव श्रीशुकवाच इत्युक्तौ तु परिक्रम्य प्रणम्य च पुनः पुनः बद्धोलुखलमामन्त्र जग्मतुर्दशमत्रां श्रीं जयश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धपूर्वार्धे नारदशापो नाम दशमोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय एकादशोऽध्यायः श्रीशुकवाच गोपानन्दादयः श्रुत्वा द्रम्योपततो रवं तत्राजग्मुकुरश्रेष्ठ निर्घातभयसंगता भूम्यां निपततो तत्र ददृश्यमलार्जुनो बभ्रुमस्तदभिज्ञाय लक्ष्यं पतनकारणम् उलूखलं विकर्षन्तं दाम्ना बद्धं च बालकं कश्येदं गत आश्चर्यमुत्पादति कातरः बालावचुरनैरेति तिर्यग्गतमुलूखलं विकर्षतामध्यकेन पुरुषाविपचक्ष्महि न ते तदुक्तं जगुर्न घटेतेति तस्य तत् बालेश्वोत्पाटनं द्रवो केचित् सन्दिग्धचेतसा उलूखलं विकर्षन्तं दाम्ना बद्धं समात्मजं विलोक्यनन्द प्रसद्वदनो विम्बोचः गोपीभिस्तोभितो नृत्यद् भगवान्
बालवत् क्वचित् उद्गायति क्वचिन्मुग्धस्तद्वशोदारयन्त्रवत् विवर्ते क्वचिदाज्ञप्तपीठकोन्मादकपादुकं बाहुक्षेपं च कृते स्वानां च प्रीतिमावहन् दर्शयंस्तद्वदां लोक आत्मनो भृत्यवश्यतां ब्रजस्यो बाहवे हर्षं भगवान् बालचेष्टितैः क्रीणीः वो फलानीति श्रुत्वा सत्वरमप्यतफलार्तिधान्यमादाय यौ सर्वफलप्रदः फलविक्रयणे तस्य च तधान्यं करद्वयं फलैरपूरयद्रत्ने फलभाण्डमपूर्य सरित्तीरगतं कृष्णं भग्नार्जुनमथाहयत् रामं च रोहिणीदेवी क्रीडन्तं बालकैर्वशं नोपयातं यदाहूतो क्रीडासङ्गेन पुत्रको यशोदां प्रेषयामास रोहिणीपुत्रवत्सलाम् क्रीडन्तं सा सदा बालैरतिवेलं सहाग्रजं यशोदायोः वीत्कृष्णं पुत्रस्नेहस्मतस्तने कृष्णकृष्णारविन्दाक्ष तात एहि स्तनं पिब अलं विहारे क्षच्छान्त क्रीडासान्त्रो श्रान्तोऽसि पुत्रक हे रामागच्छ तातासु सानुजकुलनन्दन प्रातरेव कृताहारस्तद्भवान् भोक्तुमर्हति प्रतीक्षते त्वां दाशार्ह भोक्षमाणो प्रजाधिपः एषावयो प्रियं देहि स्वगृहान् यात बालका धूलिधूसरिताङ्गस्त्वं पुत्रमज्जनमावह जन्मक्षमद्य भवतो विप्रेभ्यो देहिका शुचि पश्य पश्य वयस्यास्ते मातृमिष्टान् त्वं च स्नातकृताहारो बिहरश्वसुलङ्कृता इत्थं यशोदा तमशेषशेखरं मत्वा सदं स्नेहनिबद्धधीनृप हस्ते गृहीत्वा सहरामच्युतं नीत्वा स्ववाटं कृतवत्यथोदयं गोपवृद्धा महोत्पाता ननुभूया बृहद्वने नन्दादय समागम्य ब्रजकार्यममन्त्रयन् तत्रोपनन्दनामाः गोपो ज्ञानवयोधिकः देशकालार्थतत्त्वज्ञ प्रियकृद्रामकृष्णयो उत्थातव्यमदोऽस्माभिर्गोकुलस्य ते शिवि आयान्यत्र महोत्पाता बालानाम्ना श्रीहेतवः मुक्तः कथञ्चित् राक्षस्या बालज्ञायवालको यशो हरेरणुग्रहान्नो न मनश्चोपरि नापदत् चक्रवादेन नीतोऽयं दैत्येन विपदं वियत् शलायां पतितस्तत्र परित्रातः सुरेश्वरै यन्नम्रियेत द्रमयोरन्तरं प्राप्य बालकः असावन्नुतमोवापि तदप्यच्युतरक्षणां यावदोत्पादगौरिष्ठो व्रजं नाभिभवेदितः तावद्बालानुपादाय यास्याम्यन्यत्र सानुगाः वरं वृन्दावनं नाम पशव्यं नवकाननं गोपगोपीगवांसेव्यं पुण्याद्रितृणवीर्धं तत्तत्राद्यैव यास्याम सकटान्युक्तमाचरं गोधनान्यकृतो यान्तु भवतां यदि रोचते तत्श्रुत्वैकधियो गोपा साधु साध्वितपादिन व्रजान् स्वान् स्वान् समायुज्य ययुरूढपरिच्छदा वृद्धान् बालान् श्रियोराजन् सर्वोपकरणानि च अनस्वरो स्वारोप्य गोपाला यत्ता आत्मशरासनाः गोधनानि पुरस्कृत्य शृङ्गाण्यापूर्य सर्वथा तूर्यघोषेण महता ययुः स्वः पुरोहिताः गोप्यरूढतारोत्न कुचकुङ्कुमकान्तयः कृष्णलीला जगोप्रीता निष्कण्ठ्यसभासतः तथा यशोदारोहिण्या वेकं शकटमास्ते रेजतु कृष्णरामाभ्यां तत्कथाश्रवणोत्सुके वृन्दावनं सम्प्रविश्य सर्वकालसुखावहं तत्र चक्रर्वजावासं सकटैरर्धचन्द्रवत् वृन्दावनं गोवर्धनं यमुनापुलिनानि च वीक्ष्य श्रीदत्तमाप्रीति राममाधवयोर्नृप एवं रजोकसां प्रीति यच्छन्तो बालचेष्टिते कलवाक्यै स्वकालेन वत्सबालो बहुवतु अविदूरे व्रजभुव सह गोपालदारकै चारयामास दुर्वत्सा नानाक्रीडापरिच्छदो क्वचिद्बाधयतो वेणुं क्षेपणे क्षपतः क्वचित्पादैः किङ्किणीभिः क्वचित् कृत्रिमगोवृषैः वृषायमाणो नर्दन्तो युधाते परस्परम् अनुकृत्य रतैर्जन्तुश्चेरतु प्राकृतो यथा कदाचित् यमुनातीरे वत्सांश्चारयतो स्वकैः वैश्यकृष्णबलियो जघान् सर्वदैत्य आत्मागमत् तं वत्सरूपिणं वीक्ष्य वत्सयूथगतं हरिदर्शयन् बलदेवाय शनिर्मुग्धवासदत् गृहीत्वा प्रपादाभ्यां सहलाङ्गूलमच्युत भ्रामयित्वा कपित्थाग्रे प्रायणोद्गतजीवितं स कपित्थिर्महाकाय पात्यमाने पपातः संवीक्ष्य भीष्मदा बालः ससंसु साधुसाध्वति देवाशपरिसन्तुष्टा प्रभुपश्ववर्षणः तौ वत्सुबालको भूत्वा सर्वलोकैकपालको सप्रातराशो गोवत्साश्चारयन्तो भजेततो स्वं संवत्सकुलं सर्वे पायष्यन्तैकदा गत्वा जलाशयाभ्यासं पाययित्वा पपर्जलं ते तत्र ददृशुर्बाला महासत्त्वमस्तदं तत्र सुरव्रजनिवृन्नं गिरेः शृङ्गमिवच्युतं सवैव को नाम महानसरोपकरूपधरेक आगत्य सहसा कृष्णं तीक्ष्णदण्डोग्रसद्बली कृष्णं महावकग्रस्तं दृष्ट्वा रामादयोर्वका बभूवरेन्द्रयाणीव विना प्राणं विचेतसः तं तालमूलं प्रदन्तमग्निमद् गोपालसोनं पितरं जगद्गुरो चच्छर्द सद्योतिरुषाक्षतम्बक स्तुण्डेन हन्तं पुनरभ्यपद्यत तमापतन्तं स निगृह्यतुण्डयोर्दौर्भ्याम्बकं कंससकं सताम्पतिः पश्यत्सु बालेषु च दधारलीलया मदा बहो वीरणपद्यवोकसां तद्वकार्यं सुरलोकवासिनः समाकिरन्नन्दनमल्लिकादिभिः समीडिरे चानकशङ्कसंस्तभे तद्वीक्ष गोपाल सदाभिस्मरे भक्तं मकाश्यादुपलभ्य बालका रामादय प्राणविवेन्द्रियो गणः स्थानागतं तं परिरभ्य निवृता प्रणीय वत्सान् व्रजमेत्यतज्जगुः श्रुत्वा तद्विस्मृता गोपा गोप्यश्चातिप्रिया तथा प्रेत्यागतमिव वत्सख्यादेक्षन्त्यवदृशतीक्षणाः अहोपदाश्च बालस्य बहु मृत्युवो भवन् अप्यासीद्विप्रियं तेषां गतं पूर्वं यतो भयम् अथाप्यभिभवन्तेनं नैव ते घोरदर्शना जघांसयेनमासाद्य नश्यन्त्यग्रोपतङ्गवत् अहो ब्रह्मविदां वाचो नासत्यासन्ति करचद्गर्गो यदाह भगवान्
भगवान् बभावि तथैव तत् इति नन्दादयो गोपा कृष्णरामकथां मुदा कुर्वन्तो रममाणाश्च नाभिन्दनुभववेदनाम् एवं विहारै कौमारै कौमारं जहतुर्भजे निलायनै सेतुबन्धर्मकटोत्प्लवनादिभिः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धपूर्वार्धे वत्स बकवधो नाम एकादशोऽध्यायः। श्री राधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वादशोऽध्यायः। श्रीशुकवाच क्वचिद्वनाशाय मनोदत्त प्रजात् प्रातः समुत्थाय वैश्यवत्सपान् प्रबोधयत् शृङ्गरवेण चारुणा विनिर्गतो वत्सपुरः सरो हरिः तेनैकसाकं मृतुकासहस्रशः स्निग्धाशुषग्वेत्र विषाणवेणभः स्वान् स्वान् सहस्रो परिसङ्ख्यान्वितान् वत्सान् पुरस्कृत्य विनिर्यो धर्मदा कृष्णवत्सैर्सङ्ख्यातैर्यूथीकृत्य स्ववत्सकान् चारयन्त्योर्भलीलाभिर्विजयुस्तत्र तत्र फलप्रबालस्तवकसुमनः विच्छधातुभिः काचगुञ्जामणिस्वर्णभूषिता अप्यभूषयन् मश्नन्तोऽन्यन्यशक्यादीन् ज्ञाता नाराच्य चक्षुपुः तत्रत्याश्च पुनर्दूराद् वसन्तस्य पुनर्ददुः यदि दूरं गतः कृष्णो वनशोभेक्षणायतम् अहं पूर्वम् इति संस्पृश्यरे मिरे केचित् वेणुन् वादयन्तोऽध्यान्तः शृङ्गाणि केचन केचिद्भृङ्गे प्रगायन्तः कूजन्तः कोकिलैपरैः विच्छायापि प्रधावन्तो गच्छन्तः साधुहंसके बके रूपवसन्तश्च नृत्यन्तश्च कलापिभिः विकर्षन्तः केशबालान् आरोहन्तश्च दुरैतैर्द्रुमान् विकुर्वन्तश्च ते साकं प्लवन्तश्च पलासिषु साकं वेगर्विलङ्घन्तं श्रेयत्प्रस्रवसम्प्लुताः व्यसन्त प्रतिच्छाया सबन्तश्च प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्या दास्यं गतानां प्रदैवतेन मायाश्रितानां नरतारकेण साकं विजयुः कृतपुण्यपञ्जाः यत्पादपांसुर्बहुजन्म कृच्छतो ततात्मभिर्योगिभिरप्यलभ्य स एव यदृग्विषयः स्वयं सतः किं वण्यते दिष्टमतो व्रजोकसाम् अथागनाभाव्यतन्महासुरस्तेषां सखक्रीडनवीक्षणाक्षणमः नित्यं यदन्तर्निजजीवितेप्सुवे पीतामृतेरप्यमरे प्रतीक्षते द्रष्टार्भकान् कृष्णमुखानघासुरः कंसानशिष्टः स बकीवकानुज अयं तु मेषोधरनाशकृत्योदयोर्ममेनं सबलं हनिष्ये एतैयदा मत्स्विर्दोस्तिलाभकृतास्तदा नष्टसमाव्रजोकसः प्राणे गते भस्मसुखानुचन्ता प्रजासव प्राणवृतो हि एते इति व्यवस्याजगरं बृहद्बभुः संयोजनायाम महाद्रिपीवरं तत्त्वाद्वतं व्यात्युगहाननं तदा पथिवृषेर्गृशनाशयाखिलः धरादृष्टो जलदोत्तरष्टो दर्शनय दर्याननान्तो गृशङ्गदृष्टो ध्यान्तान्तराश्य वृथाध्वजिह्य परुषानिलस्वा सदवेक्षणोष्णः दृष्ट्वा तं तादृशं सर्वे मत्वा वृन्दावनश्रियं व्यात्वा जगरतुण्डेन यत्पृच्छन्ते स्म लीलया अहो मित्राणि गतः सत्त्वकूटं पुरस्सतम् अस्मत्सङ्ग्रसनव्यात्यव्यालतुण्डायतेन वा सत्यमर्ककरारक्तमुत्तराहनुवद्घनम् अदराहनुबद्धोरोधस्तत्प्रतिच्छायामदारुणं प्रतिस्पर्धते सृक्यभ्यां सव्यासव्येन गौदरे तुङ्गशृङ्गालयोपेतास्तद्दृष्टाभिश्चवश्यत आस्त्रितायाममार्गोऽयं रसनां प्रतिगर्जति येषामन्तर्गतं ध्यान्तम् एतदप्यन्तरान्तरं दावोष्णखरवातोऽयं श्वासवद्भाति पश्यत तद्दग्धः सत्त्वदुर्गन्ध्योऽप्यन्तरामिषगन्धवत् अस्मान्गमत्र ग्रस्तानदृष्टा नयं तथा चेत् बकवद्विनङ्क्षति क्षणादनेतेति बकारिषण्मुखं वीक्षोतशन्तं करताडनेर्युः यत्थं यथोतत्यमतज्जुभाषदं श्रुत्वा विजन्त्यत्यमृषामृषायते रक्षविदत्वाखिलभूतस्तथा स्वानां निरुद्धं भगवान् मनोदधे तावत् प्रविष्टास्तसुरोदरान्तरं परं न गिरिणा शशभसवत्सा प्रतीक्षमाणेन बकारिवेशनं हतस्वकान्तस्मरणेन रक्षसा तान् वीक्ष्य कृष्णः सकलाभयप्रदो यनन्यनाथान् स्वकदारवच्युतान् दीनाश मृत्यो जठराग्निघासान् गृणादतो दृष्टकृतेन विस्मिता कृत्यं किमत्राश्च खलश्च जीवनं न वा अमीषां च सतां विहिंसनं द्वयं कथं स्यादिति संविचिन्त्य च ज्ञात्वा विशत्तुण्णमशेषरघ्री तदा घनच्छदादेवा भयाद्दाहेति चक्रुषो जगरेषु च कंसाध्य कोणापास्तुकबान्धवा तच्छ्रुत्वा भगवान् कृष्णस्तुभ्यः सार्ववत्सकं चूर्णचिकीर्षरात्मानं दरसापप्रते गले ततोदिकायश्च निरुद्धमार्गणो यद्गीर्णदृष्टेर्भ्रमतस्तु तत्सदा पूर्णेन्दरङ्गे पवनो निरुद्धो मूर्धन्विनिस्पाट्यपुनर्गतो बहि तेनैव सर्वेषु बहिर्गतेषु प्राणेषु वत्सान् सुहृदपरेतान् दृष्ट्वा च अयोध्याय तदन्वितः पुनः भक्तान् मुकुन्दो भगवान् विनर्यो पीनाहि भोगो तदमद्भुतं महज्योतिस्वधाम्ना ज्वलयदृशोदशा प्रतीक्षखेव सदमीशनर्गमं विवेश तस्मिन् मशदान्दुभोगसां ततोतिष्ठा सुकृतोकदारणः पुष्पेषुरा अप्सरसस्य नर्तने
गीतैषु गापादिधराश्चपाद्यकै स्वभिस्व विप्राजयनस्वनेर्गणः ततद्भुतस्रोतस्वाद्यगीतिका जयानकै जयादिनैकोत्सवमङ्गलस्वनान् श्रुत्वा सुधाम्नोऽन्त्यजागतोचरान् दृष्ट्वा महिषस्य जगाम विस्मयान् राजन्नाजगरं चर्म शुष्कं वृन्दावनेद्भुतं व्रजौकसां बहुतितं बभूवा क्रीडकविहरम् एतत् कौमारजं कर्म हरिरात्मा हि मोक्षणं मृत्योपकण्डके बालदृष्ट्यो चोर्वस्मितामजे नेतद्विचित्रं मनुजार्भमायिन परापराणां परमस्य वेदस अघोऽपि यत्स्पर्शनधोदपातकः प्रापात्मसाम्यं स्वसतां सुदुर्लभं सकृत्यदंग प्रतिमांतराहिता मनोमयी भागवतीं दतो गतिं स एव नित्यात्मसुखानुभूत्यपि विदस्तमायोऽन्तर्गतिः किं पुनः सूतवाच इत्थं द्विजायादवदेव दत्त श्रुत्वा सुरातश्चरितं विचित्रं बभ्रच्छ भूयोऽपि तदेव पुण्यं वैयासकं यन्निगृहीतचेता राजोवाच ब्रह्मन् कालान्तर्गतं तत्कालीनं कथं भवेत् तत्कौमारे हरिगतं जगृहो पौगण्डकीर्वका यद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनमेतद्धरेरेव माया भवति नान्यथा वयं धन्यतमालोके गुरोऽपि क्षत्रबन्धवः यत्पवामहस्त्वत्य पुण्यं कृष्णकथामृतां श्रीशुकवाच इत्थं स्म पृष्ठ सद्वादरायणे तस्मारदारन्त यदाक्लेन्द्रियकृच्छात् पुनर्लब्धबहिर्दृशीसने प्रत्याहतं भागवतोत्तमोत्तम यजश्रीमद्भागवते महाप्राणे पारमसां संहितायां दशमस्कन्धपूर्वादे द्वादशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। तत्रयोदशोऽध्यायः श्रीशुकवाच साधुपृष्ठं महाभाग त्वया भागवतोत्तमाय यन्नो तनयशेषस्य शृण्वन्नपि कथामहो सदा मयं सारभृतां सर्गो यदर्थबाणे श्रुतिचेतसामपि प्रतिक्षणं न व्यवदच्च तस्या स्त्रियां मठानां विपसादवार्ता शृणस्वाभितो राजन्नपि गुह्यं वदामि ते ब्रूयुसग्नस्य शिष्य गुरवो गुह्यमपद तथागमनदान् मृत्यो रक्षत्वा वत्सबालकान् सरित्पुलन्मानीय भगवान् तमब्रवीत् अहो तिरम्यं पुलिनं वयश्च स्वकेले सम्पन् मृदुला च बालकं स्फुटत् सरोगन्धहृतालिपत्रकध्वनिप्रतिध्वानलसद्गृहा रसद्रुमाकुलम् अत्र भोक्तव्यमस्माद् क्षुधारिता वत्सा समीपे पपित्वा चरन्तु शनकेसृणं तथेति पायत्वार्भा वत्सनारोद्य साद्वले मुक्त्वा शक्यानि बहुजो समं भगवता मदा कृष्णस्य विश्वपुरराजमण्डले रभ्याननाफुल्यदर्शो प्रजार्वक सहोपपिष्टा विपिने विरेजुश्चदा यथाम्भोरुहकर्णिकाया केचिद्वष्पर्दले केचिद्वल्लभैरङ्कुरैफले ऋग्भिस्तग्भिर्दशग्भिश्च बभुजो कृतभाजनाः सर्वे मिथो दर्शयन्तः स्वस्वभोज्यरुचिमृतक् हसन्तो ह्यासयन्तश्चाभ्यवजन्युसहेश्वरा बिभ्रद्वेणुं जठरपटयो शृङ्गवेत्रे च कक्षे वामै पाणो मसणकबलं तत्फलान्यङ्गुलीषु तिष्ठन्मध्ये सुपरिसुरदेवरासयन्नर्मविश्वे स्वर्गे लोके मिषति बहुजे यज्ञभुग्बालकेलिः भारते वं वत्सपेषु भञ्जानेष्वच्युतात्मसु वत्सास्त्वन्तर्वने दूरं विविशस्तृणलोभिता तान् दृष्ट्वाभ्यसन्त्रस्तानोचे कृष्णोश्च भीवयं मित्राण्याशान्म भ्रमते हानेश्यवत्सकानहन् इत्युक्त्वा धृतरेकुञ्ज गह्यस्वयं गह्यरेष्वात्मवत्सकान् विचिन्वन् भगवान् कृष्ण स्वपाणिकबलो ययो अम्भोजन्मजनस्तत्त्वदन्तर्गतो मायार्भकस्ये सतो दृष्टं मञ्जुं महित्वमन्वदपि तद्भा तदवत्सानतो वत्सवान् नीत्वान्यत्र कुरुद्वहान्तरदधात् खेवस्थितो यः पुरः दृष्ट्वा घासुरमोक्षणं ब्रह्मवत प्राप्तः परं विस्मयं ततो वत्सान् दृष्ट्वेत्यपुलिनेऽपि च वत्सवान् अभावपि वने कृष्णो भुजकाय समन्ततः क्वाप्य दृष्टान्तर्विपिने वत्सान् बालांश्च विश्ववे सर्वं विधिकृतं कृष्णः सहसावजगामः ततः कृष्णो मर्दं कर्तुं तन्मातॄणां च कस्य च उभयायतमात्मानं चक्रे विश्वकृतीश्वरः यावद्वत्सवत्सकाल्पकवपुर्यावत्कराङ्घ्रादिकं यावद् यष्टिभिषाणवेणुदलशिग यावद्विभूषाम्बरम् यावत्शीलगुणाभिधाकृतिवयो यावद्विहारादिकं सर्वं विष्णुमयं गिरोङ्गबदज सर्वस्वरूपो बभौ। जाओ उधर जाओ। स्वयमात्मात्मगोवत्सान् प्रतिभार्यात्मवत्सवे क्रीडन्नात्मविहारस्य सर्वात्मा प्राविशद्व्रजं तत्त्वद्वत्सान् वतं नीत्वा तत्त्वद्गोष्ठे निवेशस तत्तदात्मा भवद्राजंस्तत्स्वत्म्यः प्रविष्टवान् तन्मातरूपेणुरवत्तरोत्थिता उत्थाप्य दोर्भिपरिरभ्य निर्भरं स्नेहस्नतस्तन्यपयः सदाशिवं मत्वा परं ब्रह्म सदानपायनं ततो नृपोन्मर्दनवज्जनेपनालङ्काररक्षातिलकाशनादिभिः संलालितस्वाचरिते प्रयर्ष्यन् सायं यतो यामयमेन माधवः गावस्ततो गोष्ठमुपेति सत्वरं ङ्कारघोषे परिहूतसङ्गतान् स्वकान् वत्सरदानपायन्
मुहुर्लिहन्त्यस्रवतो दशम्भय गोपीनां मातृतास्मिन् सर्वा स्नेहार्दतादकां विना पुरोवदास्वपि हरेस्तु कदा मायया विना व्रजोकसां सुतोकेषु स्नेहवल्याब्दमन्वहं शनैः सीमपवृधे यथा कृष्णे त्वपूर्ववत् इत्थमात्मात्मनात्मानं वत्सपालमिषेण सह पालयन् वत्सवर्षं च क्रीडे वनगोष्ठयो एकदा चारयन् वत्सान् सरामो वनमाविशत् पञ्चसासु त्रियामासु हायना पूर्णेश्वज ततो विदुराचरतो गाववत्सानपव्रजं गोवर्धनादृशरसि चरन्त्यो ददृशस्तृणं दृष्ट्वा तत्स्नेहवशोस्मृतात्मा स गोव्रजस्यात्मपदरुगमार्गः जपात्कगुद्ग्रीपदाशपच्छो गादं घृतैरास्त्रपयाजवेन समेत्य गावदो वत्सान् वत्सवत्स्योऽप्यपायन् गिलन्त्यवचाङ्गानि लिहन्त्यस्वदसंभय गोपास्तद्रोदनायासम् औघ्यलज्जोरुमन्युना दुर्गाद्वकृच्छतोऽभ्येत्य गोवत्से ददृशे सदान् तदीक्षणोत्प्रेमरसा प्रताशय जातानुरागा गतमन्यपूर्वकान् उदय्यदोर्विपरिरभ्यमूर्धने घ्राणैर्वापो प्रमामदं ते ततः प्रभयसु गोपास्तोकाश्लेषु सुनिर्वृता कृच्छासनैरपगतास्तदनो स्मृत्यदश्रभव्रजश्च रामै प्रेमर्ध्यर्भीक्ष्योत्कण्ठमनुक्षमणं मुक्तस्तनेष्वपत्येष्वप्यहेतुविदचिन्तयत् किमेतदद्भुतमिदं वासुदेविखिलात्मनि व्रजस्य सात्मनस्तोकेषु पूर्वं प्रेम वर्धते केयं वाकुदायाता देवी वा नार्यतासुरी प्रायो मायास्तु मे भरतुर्नान्या मे विमोहिनी यदि सञ्चिन्त्यदाशार्यो वत्सान् सवयसानपि सर्वानाचष्टवैकुण्ठं चक्षुषा वयुनेन स नैते सुरेशरस्यो न चेते त्वमेव भासि सविदा स्वेऽपि सर्वं पृथक्त्वं निगमात् कथं वदेत्युक्तेन वृत्तं प्रवणावलोभेत् तावदेत्यात्मभूरात्ममानेन तृट्यनेह सा पुरोवदत्तं क्रीडन्तं ददृशे सकलं हरिं यावन्तो गोकुले बालाः सवत्सा सर्व एव हि मायाशेषयानामेनाद्यापि पुनरुत्थिताः एतत्रे गोत्रत्या मन्माया मोहितेतरे तावन्तेव तत्राद्यं क्रीडन्तो विष्णुना समम् एवमेतेषु भेदेषु चिरं ध्यात्वा सा आत्मभो सत्याकेकतरेणेति ज्ञातं नेष्टे कथञ्चयन् एवं सम्मोहयन् विष्णुं विमोहं विश्वमोहनं स्वयं मायाजोऽपि स्वयमेव विमोहितः तम्यां तमो वन्नेहारं खद्योतार्चिरिवाहने महातीत्रमायुष्यं निहन्त्यात्मनि युञ्जता तावत् सर्वे वत्सपाला पश्यतो यस्य तत्क्षणात् यदृशन्तगणश्यामा पीतकौशेयवाससः चतुर्भुजा शङ्खचक्रगदाराजीविपाणयः किरीटिनः कुण्डलिनो हारिणो वनमालिनः श्रीवत्साङ्कततो रत्नकम्बुकङ्कणपाणयः नूपुरे कटकैर्भाता कटिसूत्राङ्गुलीयकै आङ्घ्रिमस्तकमापूर्णास्तुलसी नवदामभि कोमले सर्वगात्रेषु भरिपुण्यवदर्पितै चन्द्रिकावशदस्मैरे सारुणापाङ्गवीक्षते स्वकार्थानामेव रजसत्त्वाभ्यां दृष्टबालकाः आत्मादिस्तम्भपर्यन्तिर्मुदैर्मद्भिश्चराचरैः नृत्यगीताजनैकार्ये पृथक् पृथगुपासदा आणीमाद्यर्महेमभिरजाद्याभिर्विभूतिभिः चतुर्विंशतिभिस्त्वत्ते परितामहदादिभिः कालस्वभावसंस्कारकामकर्मगुणादिभिः स्वमहिद्वस्तमहिभिर्मूर्तिमद्भिरुपासदा सत्यज्ञानानन्तानन्दमात्रैकसमूर्तया अस्पृष्टभूरिमात्म्या अपीयोपनिषदृशाम् एवं सकृतदर्शाजं परब्रह्मात्मनोऽखिलानि यस्य वासा सर्वमिदं विभाति सचराचरं ततो कुतुकोदवृत्तस्तुमितैकाशकादशेन्द्रियः तद्धाम्ना भूतजस्तुष्णिं भूर्देव्यन्तीव पुत्रिका इति रेषतर्के निजमहिमनि स्वप्रमितिके परत्राजातो तन्निरसनमुख ब्रह्मकमितौ आनीशेऽपि दृष्टं किमतिमति वा मुह्यति सतीश्चादाजो ज्ञात्वा सपदि परमोजाजवनिकां ततोर्वाक्प्रतिलब्धाक्षकपरदेवदुत्थितः कृच्छ्रादुन्मील्य वै दृष्टिराचष्टेदं सहात्मना सपद्यवाविदः पृष्ठन् दिशो पश्यत पुरस्तरम् वृन्दावनं जनाजिव्यत्रमाकीर्णं मम प्रियं यत्र नैसर्गदुर्वेरसहासन् निर्मुगादयः मित्राणि वाजता वा सद्रुतरोत्तर्षकादिकं तत्रोद्वहत् पशुपवंशशिशत्वनाट्यः ब्रह्माद्वयं परमनन्तमगाधबोधं वत्स्वान् सखीनिव पुरा परितो विचिन्वदेकं सपाणिकबलं परमेष्टचष्ट दृष्ट्वा त्वरेण जधोरणतोपतिर्य पृथिव्यां बभूकनकदण्डमिवाभिपात्य स्पृष्ट्वा चतुर्मुकुटकोटिमिराङ्घ्रियुग्मं नत्वा मृदुस्वजलैरकताभिषेकम् उत्थाय कृष्णास्य चरस्य पादयोपतन्नास्ते महित्वं प्राग्दृष्टं श्रुत्वा स्मृत्वा पुनः पुनः शनैरथोत्थाय विमृज्यलोचने मुकुन्दमुद्वीक्ष्य विनम्रकन्धरकटाञ्जलिः प्रश्रयवान् समाहितः सवे पथुर्गद्गदयै लतैलया जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वादे त्रयोदशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।
ओं नमो भगवते वासुदेवाय चतुर्दशोऽध्याय श्रीब्रह्मोवाच नौमीड्यते प्रपपशे तटिदम्बराय गुञ्जापदंस परिवेच्छलसन्मुखाय वन्यस्त्रजे कबलवेत्रविषाणवेणु लक्ष्मश्रिये मृतपदे पश्वाङ्गजाय अस्यापि देववसो मदनुग्रहस्य स्वेच्छामयश्च न तु भूतमयश्च कोऽपि नेषे महितवशतं मनसान्तरेण साक्षात् विवेकमतात्मसुखानुभूते ज्ञाने प्रयासमतवाश्रमन्तयेत जीवन्ति सन्मुखर्तां भवदीयवार्तां स्थाने सदा श्रुतिगणां तमनवाङ्मनोऽभियेत्पाय शोचितजतोऽप्यसतस्त्रिलोकां ते यश्रुतिं भक्तिमदश्यते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशसेव शिष्यते नान्यथा स्थूलदशावघातिनां पुरेह भूमन् बहवो वियोगिनस्त्वदर्पितेह निजकर्मलब्धया विबुद्धिभक्तेव कथोपनीतया प्रपेदिरेञ्च तते गतिम्बरां तथापि भूमन् महिमागुणश्यते विबोधधर्मह्यत्यमलान्तरात्मभिः अविक्रियास्वानुभवाद्रूपतो यनन्यबोध्यात्मतया न चान्यथा गुणात्मनस्तेऽपि गुणान् विमातं यदावतीर्णस्य कैशिरेश्वकालेन यर्वापि मतासु कल्पेर्भूपांसवखेमेहुकाद्यवासः तत्तेन कम्पां सुसमीक्षमाणो भञ्जानैवात्मकृतं विपाकं यद्वागपर्भेर्विदधन्नमस्ते जीवेत यो मुक्त्यै पदे सदाय भाक् पश्येषमेनार्यमनन्ताद्य परात्मने त्वय्यपि मायिमायिनी मायां वितत्येक्षतमात्मवेवं ययं ज्ञानेच्छमिवार्जरग्नो अथ क्षमस्वाच तमेर्जो भवो यजानतस्त्वत्पृथगीशमानिन अजाबले पान्दतमोन्दचक्षस एष अनुकम्प्यो मयि नाथवादे वानिति क्वाहं तमो महदहं खचराग्निवार्को संविष्टताण्डघटसप्तवितस्तिकायः केदृग्विधा विगणताण्डपराणुचर्यावाताध्वरोम विवरश्य च ते महित्वम् उक्षेपणं गर्भगतस्य पादयोः किं कल्पते मातुरधोक्षजागसे किमस्तनास्तव्यपदेषु भूषितं तवास्ति कक्षै कियदप्यनन्द जगत्त्रयान्तो तदि संप्लबोधे नारायणश्वरन्द्रनाभिमालात् विनिर्गतो जस्पतिवाङ्नवीमृषा किं त्वीश्वरं तुन्नत विनिर्गतोऽस्मि नारायणस्त्वं हि सर्वदेहिनाम् आत्माश्च ईसा खिललोकसाक्षी नारायणं नरभूजलायन तच्चापि सत्यं न तवेह माया तच्चरस्तं तपसज्जगद्बुभुः किं मेन दृष्टं भगवंस्तदैव किं वा सदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्विदर्शि अत्रैव मायाधमनावतारे यस्य प्रपञ्चस्य बहिस्फुटस्य कृष्णस्य चान्द्रजठिरजनन्या माया त्वमेव प्रकटीकृतं ते यस्य कुक्षावदं सर्वं स्वात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं माया विनाद्यैव त्वदृतेश्च किं मम न ते माया त्वमादर्शत मेकोऽसि प्रथमं ततो व्रजस्वयद्वत्सा समस्तापि तावन्तोऽसि चतुर्भुजा सदखिले साकं मयोपासदा स्थावन्त्येव जगन्त्यवस्तदमिदं ब्रह्माद्वयं शिष्यते जानतं त्वत्पदवीमात्मनान्यात्मात्मना भासविदत्य मायां सृष्टा विवाहं जगतो विधान एव त्वमेष्वन्तैव त्रिनेत्र सुरेष्वसि स्वीह तथैव निश्यतिर्यक्षणयादस्त्वपि ते जनस्य जन्मासदं धर्मदनिग्रहाय प्रभो विधात सदनुग्रहाय च कोवेत्ति भूमन् भगवन् परात्मन् योगेश्वरोतिर्भवदस्त्रिलोक्यां क्व वा कथं वा कति वा कथेति विस्तारेण क्रीडसि योगमायां तस्मादतं जगदशेषमसत्स्वरूपं सुप्ना ममस्तदर्शनं पुरदुःखदुःखं त्वय्यैव नित्यसुखबोधनता वदन्ते मायादद्यदपि यत्सदिवा भावति एकस्त्वमात्मा पुरुषः पुराणः सत्य स्वयं ज्योतिरनन्ताद्य नित्योक्षरो जस्त्रुमुखो निरञ्जनः पूर्णोद्वयो मुक्तोपातितो मृतः एवं विधं त्वां सकलात्मनात्मनि स्वात्मानमात्मात्मतया विचक्षते गुरवर्गलब्धोपनिषत्स्वचक्षसा ये ते तरन्ति भवानृतां बुद्धिम् आत्मानमेव आत्मजया जानतां तेनैव जातं निखिलं प्रपञ्चतं ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवा भवो यथा अज्ञानसंज्ञो भगवन्दमोक्षद्यो नाम नान्योस्तृतज्ञभावात् अजस्रजत्यात्मनि केवले परे विचार्यमाणे तरुणाविवाहने त्वामात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अयोग्यजनताज्ञता अन्तर्भवेनन्तभवन्तमेत यत्यत्यजन्तो मृगयन्ति सन्ते असन्तमप्यन्तहिमन्तरेण सन्तं गुणं तं किमयन्ति सन्तः अथापि ते देवपदाब्जपदाम्बुजद्वयप्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन् महिम्नो न चान्ये कोऽपि चिरं विचिन्वन् ततस्तु मे नाथ स भूरिभागो भवेत्रवान्यत्र तु वाचरश्यामि येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवित पादपल्लवम् अहोति धन्यामृजगोरमण्यस्तन्यामृतं पीतमतीव ते मदा यासां विभो वत्सरात्मजात्मना यत्तृप्तयेद्यापि न चालमध्वरा अहो भाग्यं नन्दगोपव्रजोकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनं येषां तु भाग्यमहिमा च तावदास्तामेकादशैव वयं बत भूरिभागा एतदृशीकचषकैरसकृद्विवामः सर्वान् ध्रयों गृह्युतबद्ध
मधुमता सबं ते तद्भूरिभाग्यमिह जन्म किमप्यटव्यां यद्गोकुलेऽपि कतमाङ्घ्रिरजोऽभिषेकं यज्जीवितं तुरखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पत्रजश्रुतिमज्ञमेव येषां गोसनवासनामत भवान् किं देवरातेति न श्चेतो विश्वफलात् फलं तदपरं कुत्राप्यन्मह्यति सद्वेषानि बभूतनापि सकुलात् त्वामेव देवापिता यद्यमार्त्यसुहत्प्रियात्मतनया प्राणाशयास्त्वत्कृते तावद्रागादयस्तेनास्तावद्कारागृहं गृहं तावन्मोहं गृहनिकटो यावद् कृष्णनते जनाः प्रपंचम निष्प्रपंचोपि विडम्ब्यसि भूतले प्रपन्नजनतानन्दसन्ध्योऽहं प्रतिदं प्रभो जानन्त्येव जानन्तु किं बहुख्यान मे प्रभो मनसो वपुषो वाचो वैभवं तव गोचरः अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदोक्तमेव जगतां नाथो जगदे दत्तवार्पितं श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशूदधिविवृद्धकारेण उद्धर्मशार्वहररक्षितराक्षसद्रु गाकल्पमार्गमर्हन् भगवन्नमस्ते श्रीशुकवाचत्यविष्टभूमानं त्रिपरिक्रम्य पादेव नत्वाभीष्टं जगद्धाता नत्वाभीष्टं जगद्धाता स्वधाता प्रत्यपद्यत ततोऽनुज्ञाप्य भगवान् स्वभवं प्रागवस्थितान् वत्सान् पुलिनमानन्ये यथा पूर्वसकं सुखम् एकस्मिन्नपि यातेऽब्धे प्राणेशं चान्तरात्मनः कृष्णमायाताराजन् क्षणार्धं मे निरेर्भका किं किं न विस्मरन्तीह मायामोहितचेतसः यन्मोहितं जगत्सर्वम् अभीक्ष्णं विस्मृतात्मकम् ऊचुश्चुसृदाः कृष्णं स्वागतं तेतिरङ्घसा नैकोप्यभोजैकबल एहितः साधुवज्यतां ततो हसन् ऋषिकेशोऽभ्यवहत्य सहार्वगै दर्शयश्चर्माजगरं निवर्तत वनाद्वनं बर्ह प्रसून नवधात विचित्रतांग प्रोद्दाम वेणुदलशृङ्गरवोत्सवाढ्य वत्सान् गृणन्ननुगीत पवित्र कीर्तिर्गोपीदृगत्सुवृदृशे प्रविवेशगोष्ठम् नद्यानेन महाव्यालो यशोदानन्दसूनुनाथो पिता वयं चास्मदितिवाला ब्रजे जगुः राजोवाच ब्रह्मन् परोद्भवे कृष्णय्यान् प्रेमा कथं भवेत् यो भूतपूर्वशोकेषु स्वद्भवेष्वभिकथितां श्रीशुकवाच सर्वेषामपि भूतानां नृपस्वात्मे वल्लभा इतरे प्रत्यवद्यास्तद्वल्लभतये हि तथा राजेन्द्र तत्स्नेह स्वस्यकात्मानि देहिनां न तथा ममतालम्बे पुत्रवित्तगृहादिषु देहात्मवादनां पुंसाम् अपि राजन्यसत्तमा यथा देहप्रिया प्रियतमस्तथा नय्यनो ये च तं देहो विमता भाक्चेत्यर्यसो नात्मवत्प्रियः यज्जीर्यत्यपि देहेऽस्मिन् जीविता सा बलीयसी तस्मात् प्रियतमस्वात्मा सर्वेषामपि देहिनां तदर्थमेव सकलं जगदेतच्चराचरं कृष्णमेनमवेहि त्वाम् आत्मानमखिलात्मनां जगद्यताय सोऽप्यत्र देहि वा भाति मायया वस्तुतो जानतामत्र कृष्णं साष्णुचरिष्ण च भगवद्रूपमखिलं नान्यद्वस्त्य कञ्चन सर्वेषामपि वस्तूनां भावार्थो भवतिस्तथा तस्यापि भगवान् कृष्णः कमतद्वस्तुरूप्यतां समाश्रिताये पदपल्लवप्लवं महत्पदं पुण्यशो मुरारे भवां मधुरवत्सपदं परं पदं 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 यदपि पदां न तेषामेतत्ते सर्वमाख्यातं यत्पृष्टोऽहमेत्त्वया यत्कौमारे हरिकृतं पौगण्डे परिकीर्तितम् एतत् स्वयद्विश्चरितं मुरारे रघार्दनं साद्वलजे मनं च व्यक्तेतरद्रूपमजोर्भविष्टं विष्टवं शृण्वन् गणन्नेति नरोखिलार्थान् एवं विहारै कौमारं जतुर्भजे निलायने सेतुबन्धर्मकटोत्प्लवनादिविजयश्रीमद् भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वादे ब्रह्मसूत्रे नाम चतुर्दशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। अथ पञ्चदशोऽध्यायः श्रीशुकवाच ततश्च पौकण्डव्यस्ततो ब्रजे बभूव दृष्टो पशुपातलसम्मतो गाशारयन्तो सखभी समं पदे वृन्दावनं पुण्यमतीव चक्रतो तन्माधवो वेणुमुदीरयन्मनो गोपीर्गणद्भिः स्वयशोबलान्विता पशून् पुरस्कृत्य पशव्यमावशद्भिर्दुकामकुसुमाकरम्बरं तन्मज्जुघोषालिमृगध्वजाकुलं महन्मनः प्रख्यपय सरस्वता मातेन जुष्टं शतपत्रगन्धनादीक्षरन्तं भगवान् मनोदधे स तत्रारुणपल्लवश्रिया फलप्रसूनोर्वरेण पादयो स्पृशस्य काञ्चीक्ष वनस्पतिन्मुदान् स्मयन्निवाहाग्रजमादिपुरुषः। श्रीभगवानुवाच अहो अमी देववरामचार्चितं पादाम्बुजं ते स्वमनः फलार्हणं नमन्तु पादाय सखाविरात्मनस्तमोपहत्य तरुजन्म यत्कृतम् एतैलिनस्तव यशोऽखिललोकतीर्थं गायन्त आदिपुरुषानुपदं भजन्ते प्रायो मे मुनिगणा भवति यमख्यागूढं वनेऽपि न जहत्य नघात्मदैवं दत्यन्तमेषकनैड्यमुदाहरण्य कुर्वन्ति गोप्यवते प्रियमीक्षणेन सूक्तेषु कोकिलगणागृहमागताय धन्यावनोकसे
निवासयानि सदां निसर्गः धन्येयमद्यतरणे तृणवीरुजद्वत्पादास्पृशोदमुरता करजापि पृष्टा नद्योदरय खगमृगा सदयावलोके गोप्योऽन्तरेण वजयोरभयस्पृहा श्रीशुकवाच एवं वृन्दावनं श्रीमत्कृष्ण प्रीतमनापसौन्दर्यमे सञ्चारयन्यद्रे सरिद्रोद्दस्सुसानुगः क्वचित् गायत्स्यु मदान्धालिस्वनव्रते उपगीयमान च तस्रग्भिः सङ्कर्षणान्वितः क्वचिच्च कलहंसानाम् अनुकूजति कूजितम् अभिनत्यन्तं बर्हिणं हासयन् क्वचित् मेघगम्भीरया वाचा नामभिर्दूरकान् पशून् केचिदा युवती प्रीत्या गोपालमनोज्ञया चकोरक्रोञ्चक्राह्य भारद्वाजांश्च बर्हिणानुरोति स्म सत्त्वानां भीतवद्व्याघ्रसंहयो क्वचित् क्रीडापरिश्रान्तं गोपोत्सङ्गोपबर्हण स्वयं विश्रमयत्यार्यं पादसंवाहनादिभिः नृत्यतो गायतः क्वापि बल्गतो युध्यतो मिथः गृहीतहस्तो गोपालान् सन्तो प्रशंसतो क्वचित् वल्लभतल्पेषु नियुद्ध श्रमकर्षतः वृक्षमूलाश्रयसेते गोपोत्सङ्गोपबर्हणः पादसंवाहनं चक्रु केचित् तस्य महात्मनः अपरेयत पाप्मानो व्यजने समबीजयत् तन्ये तदनुरूपाणि मनोज्ञानि महात्मनः गायन्ति स्म महाराज स्नेह क्लन्नधिया शनैः एवं निगूढात्मगति स्वमाया गोपात्मजत्वं चरिते विडम्बयन् रेमे रमालालितपादवल्लभो ग्राम्ये समं ग्राम्यमधीशचेष्टितः श्रीदामा नाम गोपालो रामकेशवयो सखा स्वबलस्तोककृष्णाद्या गोपाः प्रेम्णेदमब्रुवन् राम राम महाबाहो कृष्णदुष्टनिबर्हणायतो विदूरसमयात् वनं तालालिसङ्कुलं फलानि तत्र भूरीणि पतन्ति वृत्तानि च सन्ति यत्त्ववरुद्धानि धेनुकेन दुरात्मना सोतिवीर्यसुरो राम हे कृष्ण खररूपदिक् आत्मदुल्यबलैरन्यज्ञातिभिर्बहुविवृतः तस्मात् कृतनराहारात् भीते निभ्रमत्रहन् न सेव्यते पशुगणे पक्षसङ्गैर्विवर्जितं विद्यन्ते भक्तपूर्वाणि फलानि स्रुभीनि च एष वैश्वरभिर्गन्धो विशोचीनोपगरीयते प्रयच्छतानि नः कृष्णगन्धलोभितचेतसां वाञ्छास्ति महती नाम गम्यतां यद्रोचते एवं श्रद्वचः श्रुत्वा सुहृत्प्रियचिकीर्षया प्रयश्य जग्मदुर्गोपैर्वृतोपालवनं प्रभो बला प्रविश्य बाहुभ्यां तालान् सम्परिकम्पयन् फलानि पातयामास मतङ्गजभोजसा फलानां पततां शब्दं निशम्यासुररासभा अभ्यधावत् चिद्बलं शनकं करिकम्पयन् समेत्य तरसा प्रत्यग्द्वाभ्यां पद्भ्यां बलं बलीनि हत्योरसिका शब्दं मञ्चन् पर्यसरत्खलः पुनारासाद्य संरब्धपक्रोष्ठापराक्षतः चरणावभ्रो राजन् बलाय प्राक्षपदृशा सतं गृहीत्वा प्रपदोर्भ्यामयत्वेकपाणिना चिक्षेप तृणराजाग्रे ब्राह्मणत्यक्तजीवितं तेनाहतो महातालो वेपमानो बृहत्सरा पार्श्वस्थं कम्पयन् भग्नसचान्यं सोऽभिजावरं बलस्य लीलयोत्सृष्टखरदेहतातः तालश्च कम्पिरे सर्वे महाबातिरिताय वा न्येतच्चत्रं भगवती यनन्ते जगदीश्वरे ओतप्रोतमिदं यस्मिन् सृष्टसङ्गयथापटः तथा कृष्णं च रामं च ज्ञातो यधेनुकश्ये क्रोष्टारभ्यदर्भन् सर्वे संरब्धायत बान्धवाः तास्तानापततः कृष्णो रामश्च नृपलीलया गृहीतपश्चाचरणान् प्रायणो तृणराजसु फलप्रकरसङ्कीर्णं दैत्यगेहे कदासु वीरराजभूसतालाग्रे घनेरिपुनवस्थलम् तयोस्तत्समवत्कर्मनिशम्य बुधादयमुचुपशुवर्षाणि चक्रुर्वाद्यानि तुष्टवः अथ तालफलान्यादन् मनुष्यगतसाध्वसातृणं च पशवश्चेरुर्हतधेनुककानने कृष्णः कमलपत्राच्च पुण्यश्रवणकीर्तनः स्तूयमानो नुगोगोपे साग्रजो ब्रजमावृतम् तं गोरजश्रुतकुन्तलवद्वर्ह्यवन्यप्रसूनरुचरेक्षणचारुहासं वेणुं कुणन्तमनुगैरनुगीतकीर्तं गोप्यो ददक्षतदृशोऽभ्युगमन् सुमेता पीत्वा मुकुन्दमुखसारकमक्षशृङ्गे स्थापं जोर्विरजं व्रजोषधन्वे तत्सत्कृतं समुदिगम्य विवेशगोष्ठं सव्रीडाः सुविनयं यदपाङ्गमोक्षं तयोरीश्वदारोहिण्यो पुत्रयो पुत्रवत्सले यथा कामं यथा कालं यदत्तां परमाशुसः कदध्वानश्रमो तत्र मज्जन्नोन्मर्दनादिभिः नीवीं वसत्वारुचिरां दिव्यस्रगन्धमण्डितौ जनन्यो प्रदं प्राश्य स्वाद्वन्यमुपलालितो संविश्य परसय्यायां सुखं सुसुपदर्वजय एवं स भगवान् कृष्णो वृन्दावनचरः क्वचिद्ययो रामर्ते राजन् कालन्तिं सखिभिर्वृतः अथ गावश्य गोपाशनदाघातपडे प्रपीडितः दृष्टं जलं पपस्तस्यात्रसार्ता विषदूषदं विषां वस्तुपस्पृश्य देवोपहतचेतसा निपेतुर्व्यसवः सर्वैः सलिलान्ते कुरुद्वः वीक्ष्यतान् वै तथा भूतान् कृष्ण योगेश्वरेश्वरः ईक्ष्यामृतवर्षण्या स्वनाथानान् समजीवयत् ते सम्प्रतीतस्मृतयः समुत्थाय जलान्तकात् आसन् सुविस्मृता सर्वे वीक्षमाणा परस्परम् अन्नुमंस तद्राजन् गोविन्दानुगृहीक्षतं पीत्वा वशं प्रेतस्य पुनरुत्थानमात्मनः द्विजश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे धेनुकवधो नाम पञ्चदशोऽध्यायः राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सध्यन्ति स याति परमां गतिम्।
ओम नमो भगवते वासुदेवाय षोडशोऽध्याय श्रीशुकवाच विलोक्य दूषितां कृष्णां कृष्णाय विभो तस्यावशुद्धिमन्वेच्छन्त सर्पं तद् तमुदवासयत् श्रीराजोवाच कथमन्तर्जले गाधे न्यगृह्णाद् भगवान् महीं सवे बहुयुगावासं यथासीद् विप्रकथ्यतां ब्रह्मन् भगवतस्तस्य भूम्ना स्वच्छन्दवर्तिनः गोपालोदारचरितं कस्त्रीपेयतामतं जशन् श्रीशुकवाच कालन्द्यां कालयस्यासीद्रथः कश्चिद्वशाग्निना स्रप्यमाणपया यस्मिन् पतन्त्युपरिगा खगाः विप्रस्मता विशोदोर्मेर्मारुतेनाभिमर्शदा म्रियन्ते दीर्घायस्य प्राणिनस्त्रजङ्गमात् तं चण्डवेगविषवीर्यमवेक्षतेन दृष्ट्वा नदीं च खलासंयमनावतार कृष्णकथं रमधिर्व्य ततो तितुङ्ग मास्फुट्यगाढरशोन्ननिपतद्विशोदे सर्परितः पुरुषसारनिपातवेग संशोभितो रगविशोच्छ्वसिताम्बुरासि पर्यक्लब्धो विषकषाय विभीषणोर्मेधावन् धनुशतमनन्तबलस्य किं तत् तस्य हृदे विहरतो भजदण्डघूर्णं वार्घोषमङ्गपरवा विक्रमस्य आश्रित्य तत्स्वसदनाभिभवं निरीक्ष्य चक्षुस्रवा समसरत्तदृश्यमाणः तं प्रेक्षणीय सुकुमारघनावदातं श्रीवत्सपीतवसनं स्फुटसुन्दराश्यं क्रीडन्तमप्रतिभ्रयं कमलोदराङ्घ्रिं सन्दश्य मर्मसुरसा भुजया चछाद तं नागभोगपरिवीतमदृष्टचेष्ट मालोक्य तत्प्रियसखा पशुभावृषार्दा कृष्णेर्पितात्मसुरदर्थकलत्र कामा दुःखानुशोकभयमूढधियो निपेतु गावो वृषावत्सदर्यक्रन्दमाना सदुःखिता कृष्णेन्यस्तेक्षणाभीता रुदत्यवतस्त्रे अधव्रजे महोत्पातास्त्रविधा यतिदारुणाः औत्पेतृभवद्व्यात्मन्यासन्यभयसंसिना नानालक्ष्म्याभयद्विघ्ना गोपानन्दपुरोगमाः विना रामेण कृष्णं ज्ञात्वा चारयतं गतं ते दुर्निमित्तैर्नधनं मत्वा प्राप्तमतद्विधः तत्प्राणास्तन्मनस्कास्ते दुःखशोकभयातुराः आबालवृद्धवनिताः सर्वेङ्गपशुवृत्तयः निर्जग्मुर्गोकुलादीना कृष्णदर्शनलालसातां तथा कातरान् वीक्ष्य भगवान् माधवो बलः प्रेष्यकञ्चन्नोवाच प्रभावज्ञो न जस्य स तेन वेशमाणादेतं कृष्णं सूचितया पदे भगवल्लक्षणैर्जग्पद्भ्या यमुनातटं ते तत्राब्जयवाङ्कुशासने ध्वजोपपन्नानि पदानि विस्पते मार्गे गवामन्यपदान्तरात्मने निरीक्षमाणा यौरङ्गसत्वरान्तर्दे भुजगभोगपरीतमारात् कृष्णं निरीहमुपलभ्य जलाशयान्ते गोपाशमूढदृष्णान् परितप्रशंस्य सक्रन्दनः परमकस्मलमापुरार्तः गोप्योऽनुरक्तमनसो भगवत्यनन्ते तत्सौरतस्मृतविलोकगिरस्मरन्त्य ग्रस्तेहना प्रियतमे वृषदुःखदाप्तप्ता शून्यं प्रियभ्यत्यतं ददृशस्त्रलोकं ता कृष्णमात्रमपत्यमनप्रविष्टा तुल्यभ्यथा समनुगैः स च स्रवन्त्या तास्ता प्रजप्रियकथा कथयन्त्या सत्कृष्णाननिर्वृतदृशो मृतकप्रतीकाः कृष्णप्राणान्निर्विशतो नन्दादीन् वीक्षतं नदं प्रत्यर्षेदस्य भगवान् रामकृष्णानुभाववेत् यत्तं स्वगोकुलमनन्यगतिं निरीक्ष्य स्वस्त्रीकुमारमतिदुःखे तमात्महेतो याज्ञायमर्थपदवीमनवर्तमानस्थित्वा मुहूर्तमुत्तिष्ठतुरङ्गबन्धात् तत्प्रत्यमानपपशा विथितात्मभोग त्यक्तोऽन्यवैयकुपितः स्वफणान्वजङ्गतस्थो स्वसच्छसनसन्द्रविशाम्बरीश स्तब्धे क्षणोल्मकमको हरिमीक्षमाणः तं जिह्वयादुषखया परिलेलिहानं द्वेषिक्णीयतिकरालवशाग्नदृष्टिं क्रीडन्नमं परिससार यथा खगेन्द्रोपग्रहामसोऽप्यवसरं प्रसमीक्षमाणः एवं परिभ्रमहतोजसमुन्नतां समानभ्य तत्प्रतिशिरः स्वधिरूढ आद्यः तद्मूर्ध्निरत्ननिकरस्पर्शादिताम्रपादाम्बुजोऽखिलकलादिगरोर्नर्त तं नर्तवद्यतमवेक्ष तदा तदीयत्कन्धर्वसद्यसुरचारणदेवबद्धः प्रीत्या मृदङ्गपणवानकवाद्यगीता पुष्पपहारनुतभिः सहसोपसेदो यदि यच्छरोणनमतेङ्गशते कशिष्णस्तत्तन् ममर्दखरदण्डधरोङ्घ्रिपाते क्षीणाय सौभ्रमतोल्बणमाशतो शृङ्न्यस्तभमन् परमकस्मलमापस्नागः तस्याक्षिभिर्गरलमद्भुतवद्भमत शिरस्यो यद्यत्समुन्नमतिनिश्वसतो रसोच्चै नत्यन्पदानुमनयन्तमयां बभूव पश्वे प्रपूजितैवेह पुमान् प्राण तच्चत्रताण्डवविरुग्नफणातपत्रो रक्तम् अखेरुरुपम् नृपभग्नगात्र स्मृत्वा चराचरगुरुं पुरुषं पुराणं नारायणं तमरुणं मनसा जगाम कृष्णस्य गर्भजगतोऽतिभरावसन्नं पाष्णे प्रहारपरिरुग्नफणार्थपत्रं दृष्ट्वा हिमाद्यमुपसेद्रुमस्य पत्न्यार्ताः स्लथद्वसनभूषणकेशबन्ध्यातांस्ता स्वविघ्नमनसोऽतिपुरस्कृतार्भाकायं निधाय विभूतपतिं प्रणेम साध्भ्यः कृताञ्जलिपुटा समलिष्य धर्तो मोक्षे स्वशरणदं शरणं प्रपन्नाः नागपत्न्यौचो न्यायो हि दण्डकृतकिलविशेषमिन् स्तवावतार खलनिग्रहाय रिपोसुतानामपि तुल्यदृष्टिर्धस्येदमं फलमेवानुशंसन् अनुग्रहोऽयं भवतः कृतो हि न दण्डो सतां ते खलु कल्मषापः
यद्दन्दशूकत्वमश्च देहिन क्रोधो विदेनुग्रह एव सम्मतः तपसतप्तं किमनेन पूर्वं निरस्तमानेन च मानदेन धर्मोऽथवा सर्वजनानुकम्पया यतो भवास्तस्यति सर्वजीवः कस्यानुभावस्य न देवद्महे तथाङ्घ्रिरेण स्पर्शाधिकारः यद्वाञ्छया श्रीललनाचरत्तपो विहाय कामान् सुचिरं धृतव्रता न नाकपृष्ठं न च सार्वभौमं न पारमेष्टं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा वाञ्छन्ति यत्पादरजप्रपन्नाः तदेषु स्तमोजनिः क्रोधवशोऽप्यहि स संसारचक्रे भ्रमतः शरीरिणो यदिच्छदस्याद्विभव समक्ष नमस्तभ्यं भगवते पुरुषाय महात्मने भूतावासाय भूताय पराय परमात्मने ज्ञानविज्ञाननिधे ब्रह्मणे नन्तशक्ते अगुणाय विकाराय नमस्ते प्राकृताय च कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तद्वदृष्टे तत्कर्ते विश्वहेतवे भूतमातिनन्द्रिय मनोबध्यास्यात्मने त्रिगुणेनाभिमानेन गूढस्वात्मानुभूते नमोऽनन्ताय सूक्ष्माय कूटस्थाय विपश्चिते नानावादानुरोधाय वाच्यवाचकशक्तये नमः प्रमाणमूलाय कवेशास्त्रयोनये प्रवृत्ताय निवृत्ताय निगमाय नमो नमः नमः कृष्णाय रामाय वसुदेवसुताय च प्रद्युन्मानिरुद्धाय सात्वताम्बते नमः नमो गुणप्रदीपाय गुणात्मच्छादनाय गुणवृत्तिपलक्षाय गुणदृष्टे सुसंविदे अव्यकृतविहाराय सर्वव्याकृतसिद्धये ऋषिकेश नमस्ते स्तोमनये मौनशीलिने परावरगतज्ञाय सर्वाध्यक्षाय ते नमः अविश्वाय च विश्वाय तद्दृष्टिश्च च हेतवे त्वं यश्च जन्मस्थितिसंयमान् प्रभो गुणैरनीहो कृतकालशक्तिधरेक् ततस्त्वभावान् परे प्रतिबोधयन् सतः समीक्षयामोघविहारय्यसे तस्यैव ते मुस्तनवस्त्रलोक्यां शान्ता शान्ता उत मूढयोनयः शान्ता प्रियास्ते यदुनावतं यशतां स्तातश्च ते धर्मपरीप्सये यतः अपराध सकटभर्त्या षोडभ्य स्वप्नजाकृतः क्षन्तमरसशान्तात्मन्मूढस्य त्वात्मजानता अनुगृह्य भगवन् प्राणास्ते जतिपन्नगः स्त्रीणां न साधुशोच्यानां पदे प्राणप्रदीयतां विदेहि ते किङ्करीणामनुष्ठेयं तवाज्ञा यत्श्रद्धयानुतिष्ठन् विमुच्यते सर्वतो भयात् श्रीशुकवाचथ्यं स नागपत्नीभिर्भगवान् समविष्टुतः मूर्छितं भग्नसरसं विससर्जाङ्ग्रे कुट्टनैः प्रतिलब्धेन्द्रियप्राणः कालिः शनकैर्हरिं कृच्छात् समुच्चवसनं दीनः कृष्णं प्राहकताञ्जलिः काली उवाच वयं खलासहोत्पत्न्या तामसा दीर्घमन्य वयं खलासहोत्पत्त्या तामसा दीर्घमन्यः स्वभावदस्तजो नाथ लोकानां यद् सद्ग्रह त्वया सृष्टमिदं विश्वं धातुर्गुणविसर्जनं नानास्वभाववीर्योजो यो निर्बीजस्याकृतिः द्वयं च तत्र भगवान् सर्पाजात्युर्मन्यः कथं त्यजामस्त्वन्मायां दुस्तजां मोहितः स्वयं भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वरानुग्रहं निग्रहं वा मन्यसे तद्विदेहिन श्रीशुकवाचत्याकरणवच प्राह भगवान् कार्यमानस नात्र स्थेयं त्वया सर्वसमुद्रं या हिमाचलं स्वज्ञात्यपत्यदाराढ्यो गोन्धभिर्भज्यतां नदीय एतत् संस्मरेन्मर्त्यर्सभ्यं मदनुशासनम् कीर्तयन्वयो सन्ध्योर्न यस्मद्भयमाप्नुयात् योऽस्मिन् स्नात्वमदा क्रीडे देवादिस्तपर्यज्वले उपोष्यमां स्मरन्नर्चेत् सर्वपापे प्रमुच्यते द्वीपं रमणकं हित्वा रथमेतदुपाश्रिता सैद्भ्यात् सपर्णस्त्वां नाद्यान्मत्पादलाञ्छितं श्रीशुकवाच मुक्तो भगवता कृष्णेनाद्भुतकर्मणा तं पूजयामास मुदा नागपत्न्यस्य सादरं दव्याम्बरस्रङ्मणिभिः परार्धेरपि भूषणे दिव्यगन्धानुलेपैश्च महत्योत्पलमाया मालया पूजयित्वा जगन्नाथं प्रसाद्य गरुडध्वजं तथा प्रीतव्युनज्ञातपरिक्रम्याभिवन्द्यतं सकलत्र श्वेतपत्रो दीपमभ्यर्जगामः तदेव सामर्थ्यजला यमुना निर्विषाभवत् अनुग्रहात् भगवतः क्रीडामानसरूपिणः जय श्रीमद्भागवते महापुराणे पारमहंससंहितां दशमस्कन्धे पूर्वार्धे कालीयमोक्षणं नाम षोडशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय अथ सप्तदशोऽध्याय श्रीराजोवाच नागालयं रमणकं कस्मात् तत्याजकालिह कृतं किं वा सवर्णश्च तेनैकेनासमञ्जसं श्रीशुकवाच उपहार्य सर्पजनैर्मासि मासि हि यो बलिवानस्पत्यो महाबाहो नागानां प्राङ्निरूपितः स्वं संभागं प्रयच्छन्ति नागाः पर्वणि पर्वणि गोपीथायात्मनः सर्वे सुपर्णाय महात्मने विषवीर्यमदाविष्ट काद्रवेयस्तु कालिह कदर्थीकृत्य गरुडं स्वयं तं बहुजे बलिं तच्छ्रुत्वा कुपितो राजन् भगवान् भगवत्प्रिया विजघांसुरमहावेग कालियं समपाद्रवत् तमापतन्तं तरसा विषायुधः प्रत्यभ्ययादच्छ्रुतनैकमस्तकः दद्भिसुवर्णं यदशद्याधः करालजैव चस्तोग्रलोचनः तं तार्क्ष्यपुत्रः सनिरश्मन्यमान् प्रचण्डवेगो मधुसूदनासनः पक्षेण सव्येन हिरण्यरोचसा जघान कद्रुसुतमग्रविक्रमः स्वपर्णवक्षाभिहतः कालीयोतिपविफलरथं विवेशकालन्द्य सदगम्यं द्रासदं तत्रैकदा जलचरं गरुडो भक्तमीप्सदं निर्वारितो सौवर्णाप्रसह्य क्षुतो हृत् मीनान् सुदुःखदान् दृष्ट्वा दीनान् मीनपतो हतो कृपया स्वपरिप्राह
तत्रत्यक्षे ममाचरन् अत्र प्रविश्य गरुडो यदि मत्स्यान् सखादति अद्य सद्य प्राणैर्वियोज्येत सत्यमेतद् ब्रवीम्यतां त्वं कालिः परं वेद नान्यः कश्चन लीलिः अवासीत् गरुडाद्भीतः कृष्णेन च विभासतः कृष्णं लाद्विनस्क्रान्तं दिव्यस्रग्गन्धवासदं महामणिगणाकीर्णं जाम्बूनतपरस्कृतम् उपालभ्य तदा सर्वे लब्धप्राणाय वासभः प्रमोदने वृतात्मानो गोपा प्रत्याभिरे यशोदारोहिणी नन्दो गोप्यो गोपाश्च कौरवः कृष्णं समेत्य लब्धेः आसन् लब्धमनोरथाः रामश्चाच्युतमालिङ्ग्य जहासाश्चनुभावेत् नगागावो वृषावत्सा लेभिरे परमामदम् नन्दं विप्राः समागत्य गौरवः सकलत्रकाः ओचस्ते काले अग्रस्तो दृष्ट्वा मुक्तस्तवात्मजः देहिदानं दुजातीनां कृष्णनिर्मुक्तिहेतवे नन्दः प्रीतमनाराजन् गासवर्णं तदा दिशोदापि महाभागा नष्टलब्धप्रजासति परिष्वज्याङ्गमारोप्य ममोचाश्रुकलां मुहूर्तां रात्रिं तत्र राजेन्द्र छत्रभ्यां समकर्षदाः ओषोर्वजोकसौगाव कालिन्द्या उपकूलतः तदा शुचिर्वनोद्भूतो दावग्ने सर्वतो व्रजं सप्तं निशीत आवृत्य पृथग्धूमुपचक्रमे तदोत्थाय सम्भ्रान्ता दुह्यमाना व्रजोकसः कृष्ण जस्ते शरणं मायामनुजमीश्वरं कृष्ण कृष्ण महाभाग हे रामामित विक्रम एष घोरतमोविन्यस्तावकान् कृषदेहिनः स्वदस्त्रान्नः स्वान् पाहि कालाग्नेसृत प्रभो न शक्नोमस्त्वचरणं सन्त्यक्तो मकतो भयं यत्तं स्वजनवैक्लव्यं निरीक्ष्य जगदीश्वर तमग्निमपिबत्तीव्रम् अनन्तोऽनन्तशक्तिधृक् यज श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धपूर्वार्धे दावाग्निमोचनं नाम सप्तदशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओम नमो भगवते वासुदेवाय अष्टादशोऽध्यायः श्रीशुकवाच कृष्ण परिवृतो ज्ञाते भिर्मतितात्मभिः अनुगीयमानोऽन्यपश्यद् गोकुलमण्डितं व्रजे विक्रीडतोरेवं गोपालच्छद्ममाया ग्रीष्मो नामर्तुरभवान्याति प्रियाच्छरीणां स च वृन्दावनगुणैर्वसन्त इव लक्षतः यत्रास्ते भगवान् साक्षात् रामेण स केशव यत्र निर्झर निर्ह्लाद निभृस्तनझल्लिकं शश्वतत्स्वीकरर्जेश ध्रुवमण्डलमण्डितं सरित्सरः प्रस्रवणोर्विवायुना कल्लुहारकञ्जोत्पलरेणुवाहिना न विद्यते यत्र वनौकसाम्दवो न विद्यते यत्र वनौकसाम्दवो निदागबन्ह्यर्कभवोति शाद्वले अगाधतो यज्ञनिधि तटोर्मिभिः द्रवत्पुरिष्या पुलिने समन्ततः न्यत्र चण्डा शुकरा विशोल्वणा भुवोरशंसाद्वलितं च गृह्णते वनं कुसुमितं श्रीमन्नदच्चत्रमिगत्वजं गायन्मयूरभ्रमणं कूजत् कोकिलसारसं क्रीडिष्यामाणसत्कृष्णो भगवान् बलसंयुतः वेणुं विरणयन् गोपिर्गोधने संवृतो विशत् प्रबालबर्ह्यस्तवकस्त्रगधातु कृतभूषणाः रामकृष्णादयो गोपान्नन्यतिर्ययुधुर्जगोः कृष्णश्नत्यन् केचिज्जगो केचेदवादयन् वेणुपाणितले शृङ्गे प्रशंसतरथापरिः गोपजातिप्रतिच्छन्नो देवा गोपालरूपिणः ईडिरे कृष्णरामो च नटा इव नटं नृप ब्राह्मणे लङ्घने क्षेपे रास्फोटनविकर्षणैः चिक्रीडतो नियोध्येन काकभक्षोधरो चेत् क्वचिन्नृत्यन्तु जान्येषु गायको बाधको स्वयं ससंसतर्महाराज साधु साद्वितवादनो क्वचिद्बल्वे क्वचित्कुम्भे क्वचामलकमुष्टिभिः अस्पृश्यनेत्रबन्धाद्ये क्वचिन्मृगखगैहया क्वचिच्च दद्रुरुप्लाब्ले विविधे रूपहासकै कदाचित् स्पन्दुलिकया कर्ह्य जन्यप्रचेष्टया एवं तौ लोकसद्धावे क्रीडाविश्चेदवर्तुने नद्याद्रोणे कुञ्जेषु काननेषु सरस्सु च पशुंश्चारयतो गोपेस्तद्वने रामकृष्णयो गोपरूपे प्रलम्बोगात् सुरस्तज्वजिहीर्षया तमद्वानपि दाशार्हो भगवान् सर्वदर्शनः अन्वमोद तत्सख्यं वदं तस्य विचिन्तयन् तत्रोपाहूय गोपालान् कृष्णः प्राह विहारवेत् हे गोपाभिहरिष्यामो द्वन्द्विभूय यथा तं तत्र चक्रो परिवृडो गोपा रामजनार्दनो कृष्णसङ्घट्टनः केचित् आसन् रामस्य चापरे आचिर्विविधा क्रीडा बाह्यकलक्षणा यत्रारोहन्ति जेतारो वहन्ति च पराजिताः वहन्तो वायमानाश्च चारयन्तश्च गोधनं भाण्डीरकं नामवटं जग्मुः कृष्णपुरोगमाः रामसङ्कट्टनोयर्हि श्रीरामवृषभादयः क्रीडाया जैनस्तास्तानुः कृष्णादेव नृप अवाह कृष्णो भगवान् श्रीरामानां पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणी सुतम् अविश्वय्यं मन्यमानः कृष्णं दानवपुङ्गव बहन्द्रतधरं प्राकादवरोहणतः परं तमद्वहन् धरणीधरेन्द्रगौरवं महासुरोऽभिगतर्यो निजं बभः सा सदा पुरटपरिच्छदो विभो तडिद्युमानोडुपतिवाडिवाम्बुदः निरीक्ष तद्व पुरलम्बरे चरत् प्रदीप्तदृग्भ्रिकुटितोग्र
भ्रुकुटितटोकृतष्टकं जलशकं कटककिरीटकुण्डलत्वषाद्भुतं हलधर ईशदत्रषत् अथागतस्मृतिरभयोरिपुम्बलो विहाय सार्थमिव हरन्तमात्मना रुषा नत्सरसि दृढेन मुष्टिना सुराधिभोगितिमिव वज्ररङ्घसा स आहतः सबधि विशीर्णमस्तको मुखाद्वमन्रुधिर मपस्मृतोऽसुरः महारवं व्यसुरपत्समीरयन् गिरिर्यथा मघवत् आयुधावता दृष्ट्वा प्रलम्बं निहतं बलेन बलशालिना गोपासुभस्मदा आसन् साधु साध्वतिवादिनः आश्रितो विक्रणन्तश्चं प्रशंसा स्वस्तदर्हणं प्रेत्यागतं वालङ्घ्य प्रेम विफलचेतसा पापे प्रलम्बे निहते देवाः परमनिवृता अभ्यवर्षन् बलं माल्ये सशंसो साधु साध्विते जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रलम्बपदो नाम अष्टादशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणत क्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।